मुनित्रयं नमस्कृत्य दुःखैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 14 पाठः गतपाठः प्रवृत्तः। अस्मिन् 14 पाठे तत्र वयं सर्वादौ अभाषितपुंस्काच्च इति सूत्रे उदाहरणानि सैद्धान्तिकांश्च विचारान् पठितवन्तः। तत्र गङ्गा इति शब्दः अभाषितपुंस्कः भवति इति कृत्वा तत्र तादृशात् अभाषितपुंस्कात् विहितस्य आतः स्थाने अतः इद्वा भवति इति तत्र सूत्रस्य अर्थः दृष्टः। अतः गङ्गका गङ्गिका इति रूपद्वयं तत्र दृष्टं। केणः इत्यनेन तत्र आतः अत् इति जातः भवति इति अपि अस्माभिः तत्र दृष्टमेव। तदनन्तरं बहुव्रीहेर्भाषितपुंस्कत्वात् ततः विहितस्य नित्यं नाम बहुव्रीहौ तु अभाषितपुंस्कत्वं न भवति, भाषितपुंस्कत्वं भवति। अतः अज्ञाता अखट्वा अखट्विका इत्येव भवति इति तत्र उक्तं, नाम नित्यता एव भवति। तत्रापि शैशिके कपितु विकल्पः भवति इत्यपि तत्र उक्तं। तत्र शैशिके कपि नाम अविद्यमाना खट्वा यस्य इति एतस्मिन् अर्थे इति खलु। अथवा आं सत्यं, तत्रैव नाम शैशिकः कप् यदि प्रत्ययः विधीयते तदा सा अवस्था भवति इति। ततः पूर्वं तु तत्र अज्ञातौ कप् प्रत्ययः अखट्व इति शब्दात् विहितः पूर्वम्। यद्यपि कपः अपि क इत्येव अवशिष्यते, अपि च अज्ञातादौ विहितः कप् प्रत्ययः तस्यापि क एव अवशिष्यते, परन्तु शैशिके कपितु विकल्पः भवति इति नाम इत्वस्य विकल्पः भवति इति तत्र व्याख्यायाम् अस्माभिः सकारणं दृष्टम्। तत्र आपोन्यतरस्याम् इति ह्रस्वविकल्पः विशेषेण तत्र दृष्टः। आवन्तस्य अङ्गस्य ह्रस्वः न भवति कपि अन्यतरस्यां नाम विकल्पेन इति। न कपि इति नित्यतया भवति, परन्तु तेन विकल्पेन भवति। अतः यत्र अ लभ्यते तत्रैव इत्वविकल्पः, यत्र अ एव न लब्धः तत्र तु आकारः तथैव तिष्ठति खलु। अतः अखट्वाकः अखट्वका अखट्विका एवं रीत्या विकल्पेन रूपाणि भवन्ति तत्र इति अस्माभिः पठितं। तदनन्तरम् आदाचार्याणाम् इति सूत्रं पठितं। पूर्वसूत्रविषये आद्वा स्यात् इति तस्य अर्थः तत्र दृष्टः। केषाञ्चन आचार्याणां मते इति। अतः तत्र गङ्गाका इत्यपि रूपं भवति। उक्तपुंसकात् तु शुभ्रिका इत्येव च तत्र उक्तं, नाम भाषितपुंसकात् तु शुभ्रिका इत्येव रूपं भवति। अभाषितपुंसकादेव आदपि विकल्पेन भवति। अतः गङ्गका गङ्गिका गङ्गाका इति रूपत्रयेन लब्धं भवति इति अस्माभिः मूलस्य समन्वयपूर्वकं पठितम्। ततश्च अनुपसर्जनात् इति अधिकारसूत्रम् आरब्धम्। उक्तम् अधिकारोऽयं यूनस्तिः अर्थात् सप्तसप्ततितमात् सूत्रात् सप्तसप्ततितमं यूनस्तिः इति सूत्रम् अपि अभिव्याप्य अयम् अधिकारः उपतिष्ठते इति। ततश्च तत्र
अग्रे आम् तत्र सिद्धान्तः कश्चन पठितः अयमेव स्त्रीप्रत्ययेषु तदन्तविधिं ज्ञापयति इति भाष्यादिषु तत्र विषयः स्पष्टीकृतः एवं खलु यतोहि तत्र कुरुचर इत्यादिषु बहुकुरुचर इत्यादिषु उपसर्जनत्वात् स्वतः एव तत्र निवृत्तिः जायते खलु नाम बहवः कुरुचराः यस्याम् इत्यादिषु अथवा नदम् अतिक्रान्त अतिनदा इत्यादिषु उपसर्जनेषु कुरुचरनदादिशब्देभ्यः टिड्ढाण इत्यादिना विधीयमानानां नियमादिप्रत्ययानां प्रसक्तिरेव नास्ति कुतः समासप्रत्ययविधौ प्रतिषेधः इति निषेधः पूर्वमुक्तः वर्तते अतः कुतः अयम् अधिकारः इति आशङ्क्यते इति चेत् व्यर्थः सन् स्त्रीप्रत्ययेषु अपि तदन्तविधिं ज्ञापयति इति सम्यक् इत्यस्ति तदनन्तरं टिड्ढाणैन्दोषजतघ्नैमात्रचितयट्ठठ्ठैङ्कैङ्कुरपः इति यत् सूत्रं वर्तते तस्य सूत्रस्य अस्माभिः आरम्भः कृतः सूत्रस्य अर्थः दृष्टः अनुपसर्जनं यट्टिदादि तदन्तं यद् अदन्तं प्रातिपदिकं ततः स्त्रियां ङीप् स्यात् इति तत्र अर्थः अस्माभिः दृष्टः ततः कुरुचरी इति रूपं साधितं टिदन्तस्य इदम् उदाहरणं दृष्टं सम्यक् तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन् तदाह उपसर्जनं यट्टिदादि इत्यादिना तदन्तमिति अग्रे उक्तं टिदन्तं ढादिप्रत्ययान्तञ्च इत्यर्थः अग्रे उक्तं टित् त्रिविधः प्रत्ययः प्रातिपदिकं धातुश्च तत्राद्यमुदाहरति कुरुचरी इति कुरुषु चरति इति अधिकरणे उपपदे चरेष्टः इति कर्तरिटः टकारः इत् उपपदसमासः अतः कुरुचर ई टिदन्तत्वात् ङी प्रत्ययः तस्य ई इति अवशिष्टः कुरुचर इत्यत्र रेफोत्तरवर्तीयः अकारः तस्य लोपः कुरुचर ई कुरुचरी इति सिद्धे ततः तत्र सुप्रत्ययः भवति तस्य हल्यादिना लोपः भवति इति चापि अस्माभिः पूर्वं पठितमेव अस्ति सम्यक् अत्रैव केचन सैद्धान्तिकाः विचाराः अग्रे क्रियमाणाः वर्तन्ते तान् वयम् अग्रिमे पाठे पठिष्यामः अधुना तावत् अग्रिमस्य पाठस्य आरम्भः क्रियते एतावान् विषयः अस्माभिः एतावता गते पाठे पठितः अयञ्च चतुर्दशः पाठः अस्य प्रकरणस्य सम्पन्नः अधुना तावत् पञ्चदशः पाठः अस्माकं क्रमे स्त्रीप्रत्ययप्रकरणस्य अस्य अग्रे आरब्धो भवति सम्यक् आम् पञ्चदशे अस्मिन् पाठे कथयति अग्रे व्याख्याता न च प्रत्ययस्य एव अत्र टित्वात् प्रत्ययग्रहणपरिभाषया च्यर इत्येव टिदन्तम् एवं खलु प्रत्ययः अत्र टित् वर्तते एवं खलु प्रत्ययग्रहणे तदन्ताः ग्राह्य अतः चर इत्यस्य एव टिदन्तत्वं वर्तते न तु कुरुचरशब्दस्य एवं खलु न कुरुचरशब्दः न टित् प्रत्ययः अत्र टित् मानव अतः टिदन्तं किं यस्य अन्ते टित् वर्तते सः कः चार इति न तु बहु कुरुचर इति खलु तदादिनियमादिति वाच्यं नाम यस्मात् प्रत्ययः विहितः तदादेरेव ग्रहणम् एवं खलु तर्हि प्रकृते तत्र चर इत्येव टिदन्तं भवति बहु तत्र कुरुचरशब्दः टिदन्तत्वं न भजते इति कृत्वा कुरुचरशब्दात्
गुरुचरशब्दस्य टिदन्तत्वं मत्वा कथं वा ङीपत्र क्रियते इति न वाच्यम् इति पूर्वपक्षिणा यदा क्षिप्यमाणं वर्तते तन्न वाच्यम् इति उच्यमानं वर्तते। कुतः कथयति तत्र कारणं कथयति। यद्यपि अयं विचारः मौलेनोक्तः तथापि यथामति अत्र अवगन्तुं यत्नः कर्तुं शक्यः। कथयति नदट देवट इत्यादेः अप्रत्ययस्यापि टितः सत्त्वेन नदट देवट एते प्रत्ययाः न सन्ति। एते तदेव शब्दरूपाः अथवा प्रातिपदिकभूताः एव वर्तन्ते, परन्तु टितः वर्तन्ते। टितौ स्तौ स्तः एतौ नदट देवट कथयति इत्यादेः अप्रत्ययस्यापि टितः नाम अयं तु प्रत्ययः नास्ति तथापि टित्करणं तत्र कृतं वर्तते। कथयति टितः सत्त्वेन तत्र प्रत्ययग्रहणपरिभाषायाः अप्रवृत्तौ नाम प्रत्ययग्रहणपरिभाषायाः प्रवृत्तिरेव न भवति। यतोहि सामान्येन टितः इति उक्तं क्व टिढण इति सूत्रे टितश्च प्रत्ययाः एव न भवन्ति, परन्तु तत्र प्रातिपदिकानि अपि भवन्ति अथवा शब्दरूपाणि अपि सन्ति। अतः सा परिभाषा तत्र नोपतिष्ठते। कथयति येन विधिः इति टिदन्तत्वस्य कुरुचरशब्दे सत्त्वात् इति। अतः येन विधिस्तदन्तस्य इति पुरस्कृत्य टिदन्तत्वं यद् वर्तते तत् कुरुचरशब्दस्यापि भवत्येव इति तत्र कञ्चन पूर्वपक्षम् उपस्थाप्य तस्य निरासः अत्र कृतः। अतः अत्र ङी भवत्येव भोः इति उक्तम्। इति तु टित् प्रत्ययान्तत्वात् ङीपः उदाहरणं प्रस्तुतं। समीचीनम्। अधुना तत्र कथयति अथ द्वितीयं टितम् उदाहरति। द्वितीयं टितं नाम प्रातिपदिकं यत् टितं भवति, यत् प्रातिपदिकं यत् टित् भवति तस्य उदाहरणं प्रस्तौति इति। नदट् नदड् इति कथयति पचादिगणे पठितं प्रातिपदिकमेतत्। पचादिगणः क्व भवति नन्दिग्रहि पचादिभ्यो ल्युणिन्यचः इत्यत्र खलु तत्र इदं प्रातिपदिकं पठितं वर्तते इति कथयति। कथयति तृतीयं तु कृदन्ते स्तनन्धयीत्युदाहरिष्यते। अस्तु, तृतीयस्य विषयः पश्चात्। आदौ नदट् नदी इत्यस्ति, सम्यक्। तर्हि नदट् इति अस्ति, सः टित् वर्तते, टकारस्य इतसंज्ञा भवति। इतसंज्ञाकारणात् तत्र यः नाम तस्य तु लोपः भवति। टकारस्य इतसंज्ञा अस्ति इति कृत्वा लोपः भवति, नद इति अवशिष्यते। तदनन्तरं तत्र ङि प्रत्ययः आयाति, तस्य इ इति अवशिष्यते। अतः नद इ, सम्यक्। अकारः यः वर्तते तस्य अकारस्य यस्येति च इत्यनेन लोपः भवति, यतोहि भसंज्ञा अस्ति इति कृत्वा। आम्, यस्येति च इत्यनेन लोपः भवति। ततः नद इ, नदी हल्ङ्यादिना सोर्लोपे सति नदी इति रूपं सिद्धं भवति, सम्यक्। अग्रे कथयति तृतीयस्य तु नाम उक्तं खलु मूले धातुश्च इति। तृतीयस्य कृदन्ते स्तनन्धयीत्युदाहरिष्यते। तत्र स्तन इति उपपदे धेट् पाने इति धातुः भवति, एवं खलु। कः धातुः? धेट् पाने, सः टित् भवति, तस्य धे इति अवशिष्यते, स्तन्धे इति आयाति। सः टित् इति कृत्वा टित्वात् ङी प्रत्ययः भवति। तत्र विकरणप्रत्ययः अपि भवति, अयादेशः भवति, स्तनन्धय इ। यतोहि अदन्तमपि अपेक्षितं खलु। किमुक्तम्? अनुपसर्जनात् अनुपसर्जनं यट्टिदादि तदन्तं यत् अदन्तं प्रातिपदिकम् इत्यपि स्मर्तव्यम्।
अतः तद् कृदन्ते एव उदाहरिष्यते। तत्र स्तनन्धय इ स्तनन्धय इ यस्य चैतन्येन पुनः अकारः लोप्यते। स्तनन्धय् इ स्तनन्धयी इति प्रयोगः कृदन्तेषु उदाहरिष्यते। सम्यक्। ततः अग्रे कथयति। उपसर्जनत्वविशेषणस्य प्रयोजनमाह इति। तत्र नदी इति प्रदत्तं, नाम एकमेकम् उदाहरणं प्रस्तुतं। किञ्च अन्ये सन्ति खलु ढाणादयः, ढ अण अञ् इत्यादयः, तेषाम् उदाहरणानि अग्रे वक्ष्यन्ते। नाम मध्ये केचन सैद्धान्तिकाः विचाराः कथनीयाः वर्तन्ते। ततः परं ढाणादीनामपि उदाहरणानि सर्वाणि अपि पश्चात् कथयिष्यन्ते। ततः अग्रे उच्यते। आम्, उपसर्जनत्वविशेषणस्य प्रयोजनमाह। क्व उपसर्जन अनुपसर्जनत्वस्य इत्यस्य सूत्रार्थे तत्र अनुपसर्जनात् इत्यनुवृत्तं खलु। अतः सूत्रार्थः कः कृतः? अनुपसर्जनं यट्टिदाति। एते टिदादयः ये वर्तन्ते अथवा टिदन्तादयः ये वर्तन्ते तेषाम् अनुपसर्जनत्वं स्यात्, तदा एव ङीप्, अन्यथा न इत्युच्यते। अतः कथं किं प्रयोजनम् इति चेत् उपसर्जनह्रस्वत्वान्नेह बहुकुरुचरेति इति मूले पश्यन्तु। बहुकुरुचराः इत्यस्ति खलु, तत्र कथ्यते बहवः कुरुचराः यस्यामिति विग्रहः, एवं विग्रहः क्रियते। लौकिकविग्रहः एषः। अलौकिकविग्रहः कथं? बहुजस् कुरुचरजस्, बहुकुरुचर। ततः तदेव अत्र टाप् प्रत्ययः एव भवति। बहुकुरुचर बहुकुरुचरा इति भवति। कथयति बहुव्रीहिः अयम् अन्यपदार्थप्रधानः इति। ततश्च टितः टप्रत्ययस्य उपसर्जनत्वान् ङीप्। अत्रापि टप्रत्ययः चरेष्टः इत्यनेन बहुकुरुचरशब्द इति बहु इति अधिकरणे उपपदेशति। टप्रत्ययः यथा कुरुचर इति शब्दे कृतः खलु, तद्वत् प्रकृते अपि भवति। सम्यक्। अतः टित् वर्तते यः तत्र टप्रत्ययः, तस्य उपसर्जनत्वं भवति। कुतः? अन्यपदार्थप्रधानत्वात्। अत्र टितः वा टिदन्तस्य वा अर्थप्राधान्यं नास्ति, अतः उपसर्जनत्वं प्रकृते वर्तते, अतः ङीप् न भवति। कुतः? तत्र नाम उक्तं खलु अनुपसर्जनं यत्टिदादि तदन्तं यददन्तं तस्मात् ङीप् भवति इत्युक्तं खलु। अतः इदम् अनुपसर्जनभूतं नास्ति, उपसर्जनभूतम् एव वर्तते। सम्यक्। इत्येतावानेव मूलस्य आशयः वर्तते। अतः टावेव भवति, ङीप् न भवति इति। एवं खलु। परन्तु अत्र उद्ग्रन्थस्थः कश्चन विचारः व्याख्यात्रा उच्यमानः वर्तते। प्रौढमनोरमाग्रन्थे विचारः कृतः भवति। इतः अग्रिमः विचारः। मूले यदि अवगमनं जातं तर्हि वयम् एतं विचारं यथा सामर्थ्यं यथा शक्ति अवगन्तुं शक्नुमः। एवं खलु। तस्य अवगमनं कर्तुं यत्नं कर्तुं शक्नुमः। कथयति अनुपसर्जनत्वस्य प्रातिपदिकविशेषणत्वे तु खलु सूत्रार्थः अतीव विचिन्त्य कृतः वर्तते। अत्र सूत्रार्थं यत् कृतं वर्तते तथा रीत्या सूत्रार्थकरणे अपि रहस्यं वर्तते। पुनः पश्यन्तु, अनुपसर्जनं यट्टिदादि, टिदादि यद् वर्तते तस्य विशेषणत्वेन अनुपसर्जनमिति स्वीकृतं वर्तते। तदन्तं यद् अदन्तं प्रातिपदिकमिति पृथक्तया स्वीकृतं वर्तते। तदेव कथयति
अनुपसर्जनत्वस्य प्रातिपदिकविशेषणत्वे तु ङीबत्रदुर्वारः इति। नाम अनुपसर्जनत्वं यद् वर्तते तस्य प्रातिपदिकविशेषणत्वं यदि स्वीक्रियेत, टिदादीनां विशेषणत्वं नोच्यते, प्रातिपदिकस्य यदि विशेषणत्वम् उच्यते तर्हि तु अत्र ङीप् दुर्वारः, तदा तु अत्र ङीप् भवत्येव इति। कुतः इति चेत् इदानीं यदि प्रातिपदिकस्य विशेषणत्वं स्वीक्रियते अनुपसर्जनम् इति खलु, तदा तत्र प्रातिपदिकं भवतु कीदृशं वा भवतु वा न वा, तदा तु प्रकृते ङीप् यः प्रत्ययः वर्तते तस्य प्राप्तिः भवत्येव इति कथयन्नस्ति। अत्र नाम क्व नाम तदेव बहुकुरुचर इत्यत्र वा न वा। तर्हि तदेव नाम प्रकृते तदन्तस्यापि नाम तादृश अनुपसर्जनान्तस्यापि प्रातिपदिकस्य, अनुपसर्जनं प्रातिपदिकं यस्य अन्ते अस्ति तस्यापि ततः अपि तत्र ङीपः प्रसक्तिः भवति स्म। अतः अनिष्टं रूपं भवति स्म, बहुकुरुचरी इति भवति स्म। इदानीम् इतः अग्रिमः विचारः यः वर्तते तदर्थम् ईषत् तद्धितपरिचयः अपेक्षितः भवति। अतः तद्धितान् पठित्वापि वयम् अत्र पुनः दृष्टिं कर्तुं शक्नुमः। तथापि यावत् शक्यम् अधुना पङ्क्तीनां सामान्यं समन्वयनं कृत्वा अग्रे गच्छामः। कथयति अतएव आपिशलिना प्रोक्तम् अधीते आपिशला ब्राह्मणी इत्यत्रापि न ङीप्। अतएव नाम कदा यदा अनुपसर्जनत्वस्य प्रातिपदिकविशेषणत्वं न स्वीक्रियते, अपि तु टिदादीनामेव टिदादीनामेव अनुपसर्जनत्वं विशेषणत्वेन स्वीक्रियते, यथा च सूत्रार्थः कृतः एव अस्ति। कथयति तत्र हि आपिशलिना प्रोक्तम् इत्यर्थे तेन प्रोक्तम् इत्यणि आपिशलशब्दः का स्थितिः जायते, आपिशलि इति शब्दः भवति मूलतः, ततः अण् इति प्रत्ययः विधीयते, पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृत्तिः भवति। आपिशल अण् अ इति तस्य अवशिष्टः भवति, इकारस्य लोपः भवति, आपिशल् आपिशला खलु। कथयति आपिशलमधीते इत्यर्थे तदधीते तद्वेद इत्यणि आपिशलशब्दात् अण् भवति। एषः यः आपिशलशब्दः साधितः खलु, तस्मात् पुनः आपिशलम् अधीते इत्यर्थे तदधीते तद्वेद इत्यस्मात् अणि पुनः आपिशल इत्यस्मात् अण् प्रत्ययः भवति। अध्येत्रण भवति एषः, अग्रे पठिष्यते। कथयति प्रोक्ता लुक् इति लुप्ते इत्यनेन तस्य अणः लुप् क्रियते। स्त्रियाम् अदन्तत्वात् टापि आपिशला इति रूपं भवति। सम्यक् वा न वा। आदौ तत्र तदेव आपिशलिना प्रोक्तम् इत्यर्थे तेन प्रोक्तम् इत्यनेन अणि आपिशलशब्दः भवति। पुनः आपिशलिना प्रोक्तम् अधीते इत्येतस्मिन् अर्थे आपिशलशब्दात् पुनः तदधीते तद्वेद इत्यस्मात् अण् प्रत्ययः भवति। तस्य च अण् प्रत्ययस्य प्रकृते प्रोक्ता लुक् इत्यनेन सूत्रेण लुक् भवति। सम्यक् कथयति इति लुप्ते स्त्रियाम् अदन्तत्वात् टापि आपिशला इति रूपम् इति।
एवं खलु। अग्रे कथयति अनुपसर्जनात् इत्यस्य प्रातिपदिकविशेषणत्वे एषः व्युत्पत्तिविषयः सम्यक्तया अवगम्यते चेत् अग्रिमः अपि विषयः अत्र अवगतः भवति। कथयति अनुपसर्जनात् इति यदि प्रातिपदिकस्य विशेषणत्वं स्वीक्रियते तर्हि कथयति प्रोक्ताणन्तस्य अनुपसर्जनात् तेन प्रोक्तम् इत्यस्य तु अनुपसर्जनत्वं भवति। तेन प्रोक्तम् इत्येतस्मिन् अर्थे यः अणविहितः तस्य अनुपसर्जनत्वात् स्त्रियां वर्तमानत्वात् च स्त्रियां सह विहितः वर्तनाम आपिशला ब्राह्मणी इत्येतस्मिन् अर्थे सह विहितः वर्तते। अपिशलिना प्रोक्तम् अधीते इत्येतस्मिन् अर्थे कथयति स्त्रियां वर्तमानत्वात् च अण्णन्तत्वनिबन्धनः ङीप् दुर्वारः स्यात्। नाम अण्णन्तनिबन्धनः यः वर्तते तस्मात् अत्र ङीप् भवेदेव खलु, यतोहि उपसर्जनत्वम् अनुपसर्जनत्वं तस्य वर्तते वा न वा। ततः प्रातिपदिकत्वस्य अनुपसर्जनत्वम् इति विशेषणं स्वीकृतं चेत् तर्हि प्रोक्ता अण्णन्तत्वात् स्त्रियां ङीप् प्रत्ययः स्यात्। कथयति तस्य च श्रुतटिदाद्यन्वये तु प्रोक्ताणः उपसर्जनत्वान्न दोषः इति। यदा अनुपसर्जनत्वम् इति श्रुतटिदाद्यन्वये नाम टितादिभिः सह तस्य यदा सम्बन्धः क्रियते तेषामेव टिदादिनामेव विशेषणत्वेन यदा प्रयुज्यते कथयति प्रोक्ताणः प्रोक्तार्थे यः अणविहितः वर्तते उपसर्जनत्वान्न दोषः, तस्य उपसर्जनत्वात् तत्र यः कोऽपि दोषः न भवति इति। एवं खलु, नाम ङी प्राप्तः न भवति इति भावः। कथयति अत्र नैव अध्येतृ अणतु लुप्तः, तस्य तु लोपः भवति केन प्रोक्ता लुक् इत्यनेन। कथयति अणः यः अकारः इति व्याख्यानेन वर्णाश्रयतया प्रत्ययलक्षणाभावात् इति। अणः यः अकारः तस्य लोपः भवति इति क्व प्रोक्ता लुक् इत्यत्र वर्णाश्रयता प्रत्ययलक्षणाभावः नाम तत्र वर्णाश्रये नास्ति प्रत्ययलक्षणम् इत्यपि उच्यते खलु। अतः प्रत्ययलक्षणत्वं न सम्भवति इति कृत्वा अतः प्रत्ययलक्षणत्वमेव न भवति इति कृत्वा ततः तदाश्रितः ङीपपि न भवति इति भावः इति विवक्षितं वर्तते। विशेषस्तु उद्ग्रन्थे एव द्रष्टव्यः। अग्रे कथयति न च स्त्रियाम् इत्यस्य श्रुतटिदादिविशेषणत्वात् प्रोक्ताणश्च स्त्रियाम् अवर्तनादेव न ङीपः प्रसक्तिरिति वाच्यम् इति पुनः कश्चन पक्षः आरब्धः। नाम स्त्रियाम् इत्यस्य श्रुतटितादिविशेषणत्वात् प्रोक्ताणश्च स्त्रियाम् अवर्तमानादेव नाम प्रोक्ताण यः वर्तते सः स्त्रियां तु न विधीयते। स्त्रीत्वविवक्षां कृत्वा अवश्यं विधीयते, परन्तु स्त्रियाम् इत्यर्थे न खलु विधीयते। अतः ङीपः प्रसक्तिः न भवति इति न वक्तव्यं। कथयति ज्ञापिते तदन्तविधौ प्राधान्यात् स्त्रियाम् इत्यस्य ङीप् प्रकृतिविशेषणतायाः एव उचितत्वात् इति। तदन्तविधौ ज्ञापिते सति प्राधान्यात् नाम तत्र प्राधान्यं वर्तते एवं खलु। स्त्रियाम् इत्यस्य ङी प्रकृतिविशेषणतायाः एव उचितत्वात् अन्यथा अनुपसर्जनाधिकारवैयर्थ्यात् अनुपसर्जनात् इति अधिकारस्यैव वैयर्थ्यं भवति। अग्रे कथयति अतएव धीवानम् अतिक्रान्ता अतिधीवरी इत्यादि सिद्धम् इत्यलम्। एवं नितान्तं प्रौढमनोरमा ग्रन्थस्य अयं कश्चन विचारः अत्र उपस्थापितः वर्तते। अतः तद्धितानां पूर्णतया अध्ययनं विशिष्य तत्र तद् प्रोक्तादयः अर्थाः यत्र उक्ताः वर्तन्ते तेषाम् अध्ययनं विना अवगमनं कदाचित् अत्र पूर्णतया न स्यात्। तथापि यथामति यावत् शक्यम् अत्र वयं समन्वयनं कर्तुं शक्नुमः। अस्तु, विस्तरेण तु प्रौढमनोरमा ग्रन्थः एव अत्र द्रष्टव्यः।
इदानीं वयम् अग्रे गच्छामः। यद्यपि मूले तु तत्र पूर्वं पङ्क्तित्रयेण एव विषयः समापितः सम्पन्नः जातः आसीत्। कः? उपसर्जनत्वान्न इह बहुकुरुचरा इति। अत्र उपसर्जनत्वं वर्तते, अतः इह न भवति। तत्त्वबोधिनीकारेण तु अतीव सुन्दरतया एका एव पङ्क्तिः लिखिता अस्ति। पश्यन्तु अतः बहवः कुरुचराः यस्यां सा बहुकुरुचरा इति बहुव्रीः अन्यपदार्थप्रधानः तथा च टिदन्तस्य उपसर्जनत्वान् ङीप् न इत्यर्थः। सम्यक्। तत्र बालमनोरमाकारेणापि उदग्रन्थस्थः यः विषयः उक्तः तत्रापि यथाशक्ति यथा सामर्थ्यम् उदग्रन्थम् अपि परिशील्य वयम् इतोपि प्रौढमनोरमायाः अन्यानि व्याख्यान्तराणि अपि दृष्ट्वा अत्र अवगमनं कर्तुं शक्नुमः। परन्तु मूलम् अवगतं चेत् प्रौढमनोरमायां क्रमेण यदा पठन्तः आगच्छामः तत्रापि स्पष्टता पूर्णतया भवत्येव। भवतु। इदानीं वयं मूले यः विषयः अग्रे उक्तः वर्तते तत्र चर्चां कुर्मः। अग्रे कः विषयः अस्ति उक्तः इति चेत् कथयति, व्याख्याता कथयति, स्यादेतत् इत्यतः पश्यन्तु। वच परिभाषणे इत्यस्ति। अस्मात् कर्मणि लृट् कर्मण्यर्थे लृट् प्रत्ययः भवति। वच लृट् कथयति, लृट् सद्वा इति तस्य शानजादेशः। अग्रे पठिष्यामः वयम् एतत् सूत्रम्। कर्मणि लृट् विधानमपि तत्सर्वम् अग्रे तिङन्ताधिकारे स्पष्टीभविष्यति। सम्यक्। तर्हि लृटः स्थाने शानच् इति आदेशः कृतः। का स्थितिः जाता? वच् नाम तत्र अदित् अस्ति सः धातुः, अन्त्यस्य अकारस्य इति संज्ञा भवति, लोपः तस्य लोपः इत्यनेन लोपः भवति, वच् इत्येव अवशिष्यते। अतः वच् शानच् इति भवति। शानचः आन इति अवशिष्यते। अग्रे कथयति, स्यतासि लृलुटोः इति स्यः, नाम स्य इति विकरणप्रत्ययः भवति। का स्थितिः जाता? वच् स्य कुत्वषत्वे। वच् इत्यत्र यः चकारः वर्तते तस्य चोः कुः इत्यनेन कुत्वं वक् स्य। इदानीं तदेव आदेशप्रत्ययोः इत्यनेन सूत्रेण स्य इत्यत्र यः सकारः वर्तते तस्य सकारस्य षत्वं वक् श्य, एवं खलु? वक् श्य आन इत्यपि अस्ति खलु? वक् श्य आन, वक्ष्य आन इति अग्रे सूत्रं पठिष्यते। आनेमुक्, तेन मुगागमः भवति आन इत्यस्य। अतः वक्ष्यम आन, वक्ष्यमान इति लब्धम्। अणत्वं वक्ष्यमाण इति आयातं। सम्यक्। अग्रे टाप्, वक्ष्यमाण आ। सम्यक्। वक्ष्यमाण आ इति वक्ष्यमाणा इति रूपं। सुप्रत्ययः आयाति, तस्य हल्ङ्यादिना लोपः भवति, वक्ष्यमाणा इति रूपं सिद्धं भवति। एवं खलु? तत्र कथयति, अत्र लृडादेशस्य स्थानिवत्वेन, एवं खलु? लृडादेशः कः? शानच्। शानच् खलु विहितः कस्य स्थाने? लृट् इत्यस्य स्थाने। अतः लृट् स्थानी चेत् शानच् इति आदेशः। सम्यक्। तर्हि आदेशः स्थानिवत् स्यात्, शानच् इति स्थानि लृट्वत् स्यात्। कथयति, लृडादेशस्य स्थानिवत्वेन टित्वात् उगित्वाच्च। लृट् यः अस्ति सः टिदपि अस्ति, उगिदपि अस्ति, यतोहि तत्र टकारस्य इति संज्ञा भवति, ऋवर्णस्यापि इति संज्ञा भवति, ल इति अवशिष्यते। तस्य स्थाने लादेशाः ये विहिताः ते यथायथं भवन्ति।
टित्वात् उगित्वात् च टिड्ढाणै इति उगितश्च इति च ङी प्राप्नोति। वा न वा? टिदन्तत्वमपि वर्तते स्थानिवद्भावेन शानचः, उगिदन्तत्वमपि वर्तते स्थानिवद्भावेन शानचः, अतः ङी प्राप्नोति। ङीप्यदि स्यात् तर्हि वक्ष्यमाणी इति रूपं स्यात्, वक्ष्यमाणा इति न स्यात्। रूपं तु किम् अपेक्षितं? वक्ष्यमाणा इति अपेक्षितं स्यात्। इति व्याख्या वक्ष्यमाणा अस्ति। अस्माभिः एषा व्याख्या वक्ष्यमाणा अस्ति। वयं कथयिष्यामः एतां व्याख्याम्। एवं रीत्या प्रयोगाः क्रियन्ते। सम्यक्। ततः कथयति न च स्थानिनः लृटष्टकारस्य ऋकारस्य च इत्वाश्रयणात् ङीविधेः अल्विधित्वात् अनल्विधौ इति निषेधः शङ्क्यः। अत्र पूर्वपक्षी इदानीं पुनः कथयति, भोः स्थानिवद्भावेन भवता लृटः यः धर्मः वर्तते सः धर्मः अत्र आदेशे आरोप्यते इत्येवं खलु उच्यमानं वर्तते। आदेशः शानच्, परन्तु प्रकृते स्थानिवद्भावः एव न भवति। कुतः? तदेव सः यद् शङ्कमानः वर्तते तथा न शङ्कनीयम् इति उच्यमानं वर्तते। परन्तु किं शङ्कमानः पूर्वपक्षी? तदेव स्थानिनः लृटष्टकारस्य ऋकारस्य च इत्वाश्रयणात्। एवं खलु? तत्र विद्यमानं यद् इत्वं वर्तते तच्च कस्यचित् एकस्य वर्णस्य भवति, ऋवर्णस्य वा अथवा ट वर्णस्य वा। इत्वाश्रयणात् ङीविधेः अल्विधित्वात्, ङीविधिः यः वर्तते तस्य अल्विधित्वात्, अल्विधित्वं तत्र भवति। ङीपः तु एकः अल् वर्तते। अनल्विधौ इति निषेधः शङ्क्यः। वा न वा? नाम अत्र तर्हि अत्र अनल्विधिः वर्तते, अतः स्थानिवद्भावः एव न भवति। अतः कथं वा शानचि तत्र टित्वं वा उगित्वं वा आरोप्य अत्र ङी भवति इत्युच्यते। अतः प्रकृते उगितश्च इति टिड्ढाण इति वा उगितश्च वा इति ङी न भवति, टावेव भवति इति न वक्तव्यम् इति उच्यमानं वर्तते। कुतः? तत्र कारणमस्ति अग्रे। इदानीं यत् कारणं वर्तते तत् किञ्चित् जागरूकतया अवगन्तव्यम्। अपि च एतस्य सर्वस्य अपेक्षा अस्ति, एतद् अवगन्तव्यमेव। तत्र पूर्वं तु बहुकुरुचरा इत्यादिषु प्रौढमनोरमायाम् उक्तः विचारः व्याख्यात्रा अतीव विस्तरेण उक्तं। तत्र तद्धितस्यापि कश्चन विषयः अस्ति इति कृत्वा तत्र विशेषेण तथा इतोपि प्रौढमनोरमाग्रन्थमादाय एव समन्वयनम् अहं न कृतवान्। सामान्यतया उपरिष्टात् पठितवान्। यतोहि तत् अत्रत्यस्य विचारस्य ज्ञानात् पूर्वं बहु किमपि अग्रे ज्ञातव्यं, पठितव्यं वर्तते। यद्यपि मम बुद्धौ सह ते विचाराः सन्ति, यतोहि तद्धितादीनां परिचयः अस्ति। भवद्भिः श्रोतृभिस्तु तत्रत्यः विचारः आदौ स्फुटीकर्तव्यः भवेत्। तद्धितप्रपञ्चनं सर्वं पठितं चेत् अस्य विचारस्य स्वतः एव अवगमनं भवतामपि भविष्यति। परन्तु अत्र तु मूले सम्बन्धः अस्ति।
यतोहि पूर्वं तु उपसर्जनत्वान् नेह बहुकुरुचरः इति मूले सामान्यतया ज्ञायते। आम्, उपसर्जनत्वम् अस्ति, अतः अनुपसर्जनात् इति अधिकारः भवति इति कृत्वा प्रकृते उपसर्जनत्वे सति ङीप् न भवति, अनुपसर्जनादेव ङीप् भवति इत्युच्यते। परन्तु अत्र तथा नास्ति। अत्र तु सर्वोऽपि विचारः एषः अवगन्तव्यः। यः उद्ग्रन्थस्थः विचारः अस्ति तमहम् आदौ एव वदामि। प्रकृते तु अयं विचारः अवगन्तव्यः एव, अन्यथा शरणं नास्ति, अन्यथा मूलस्य अभिप्रायः अवगतः न स्यात्। अस्तु, किं कथयति? न च स्थानिनः एवं पूर्वपक्षः श्रुतः कथयति इति न शङ्क्यः इत्युक्तं, नाम निषेधः न च शङ्क्यः एवम् अन्वयः वर्तते। कुतः न शङ्क्यः? नाम स्थानिवद्भावः न भवति अत्र इति कुतः उच्यते? स्थानिवद्भावः अत्र न भवति इति अधुना वयं प्रतिपादयामः। नाम स्थानिवद्भावः नैव, स्थानिवद्भावः न भवति इति पूर्वपक्षिणा प्रतिपादितं खलु, परन्तु तथा न भवति इति वयम् अधुना प्रतिपादयामः। नाम अत्र अनल्विधावपि स्थानिवद्भावः भवति इति प्रतिपाद्यते अधुना। कथं कथयति? घुमास्थः गापाजहाति सांहलिति ङिति विहितस्य ईत्वस्य न ल्यपि इति निषेधेन लिङ्गेन अनुबन्धकार्ये अनल्विधौ इति निषेधाभावज्ञापनात् इति। एवं खलु? उदाहरणाय प्रदाय इति अस्ति एकम् उदाहरणं। किं? प्रदाय, उपसर्गपूर्वकात् दा धातोः क्त्वा प्रत्ययः विधीयते समानकृतयोः पूर्वकाले इति सूत्रेण। तस्य त्वा इति प्रत्ययस्य स्थाने तत्र ल्यप् इति प्रत्ययः भवति। केन? ल्यप् प्रत्ययविधायकं सूत्रं समासेन पूर्वोक्तो ल्यपु इति भवति। सम्यक्। तर्हि तत्र उच्यते नाम घुमास्तागापाजाहाति संहलि इति ङिति विहितस्य, नाम ङिति परतः ईत्वस्य निषेधः न ल्यपि इत्यनेन उच्यते। घुमास्तागापाजाहाति संहलि इत्यस्य उदाहरणं भवति यथा दीयते, दा इति धातुः भवति, ततः यक् इति प्रत्ययः भवति। तदा दा इत्यस्य यः आकारः भवति तस्य ईत्वं भवति, दीयते इति भवति। धीयते, दे धीयते, मीयते इत्यादीनि रूपाणि भवन्ति। घुसंज्ञकानाम् अङ्गानां मास्थागापजाहाति एते जहाति सा इत्येतेषां च हलादुक् परतः ईकारादेशः भवति इत्युच्यते। तस्य अत्र प्राप्तौ सत्यां न ल्यपि इति निषेधः उच्यते, नाम ल्यपि परतः। सम्यक्। ल्यपि परतः घुमास्थागापाजाहाति सामे इत्यनेन प्राप्तं यद् ईत्वं तस्य निषेधः उच्यते। वा न वा? इदानीं न ल्यपि इति निषेधः किमर्थं वक्तव्यः? यतोहि तत्र ईत्वं प्राप्यमाणं वर्तते खलु। केन? घुमास्थागापाजाहाति संहलि इत्यनेन। तस्य निमित्तं किं? ङित् परकत्वम् अपेक्षितं। कित्वा ङित्वा परतः अपेक्षितः। ल्यप् कित् अथवा ङित् अस्ति वा? भवन्तः कथयन्ति सूत्रान् नास्ति। एषः तु लित् अस्ति, पुनश्च पित् अस्ति, य अवशिष्यते, तावदेव। वा न वा? अतः न ल्यप् सूत्रान् ङित् नास्ति एव, तर्हि घुमास्तागापाजाहाति इत्यस्य प्राप्तिरेव न भवति। प्राप्तिरेव न भवति चेत् न ल्यपि इति सूत्रस्य आरम्भोऽपि व्यर्थः खलु। व्यर्थः खलु। इति चेत् व्यर्थः न, ल्यप् किदेव वर्तते। कथं? त्वा इति प्रत्यये यदि त्वं वर्तते तच्च तस्मिन् वर्तमाने एकस्मिन् वर्णे क इत्यत्र वर्तते, तत् स्थानिवद्भावेन ल्यपि प्रविशति। आदेशः स्थानिवत् स्यात्।
प्रकृते च अनल्विधिः वर्तते वा न वा? अतः एतेन किं ज्ञाप्यते पश्यतु न ल्यपि इति लिङ्गेन अनुबन्धकार्ये अनल्विधौ इति निषेधः भावज्ञापनः नाम अनल्विधौ इति निषेधः अनुबन्धकार्ये न प्रवर्तते अल्विधौ न अनल्विधिः इति न अल्विधिः अस्ति प्रकृतिः अल्विधौ स्थानिवद्भावः न इत्युच्यते खलु अतः अल्विधौ प्रकृते स्थानिवद्भावः न इति निषेधः न प्रवर्तते न ल्यपि इति निषेधकारणात् अन्यथा प्रकृते अल्विधौ अपि स्थानिवद्भावस्य अप्रवृत्तिः स्यात् अप्रवृत्तिः यदि स्यात् तर्हि क्त्वा इत्यस्य विद्यमानं कित्वं यच्च अलाश्रयं निमित्तीकृत्य प्रवर्तते तत् कित्वं ल्यपि न प्रविशेत् ल्यपि यदि न प्रविशेत् तर्हि ल्यपः कित्वा भावात् घुमास्तागापजहात्सम् इत्यस्य प्रवृत्तिरपि न स्यात् अस्य प्रवृत्तिः यदि न स्यात् तर्हि न ल्यपि इति निषेधः अपि व्यर्थः स्यात् अतः न ल्यपि इति निषेधः व्यर्थः सन् अत्र ज्ञापयति किं ज्ञापयति इति चेत् अनल्विधौ न अनुबन्धकार्ये अनल्विधौ इति निषेधः न प्रवर्तते अनुबन्धकार्ये कर्तव्ये अनल्विधौ इति निषेधः न प्रवर्तते तदेव कथयन्नस्ति अनुबन्धकार्ये अपि अनल्विधौ इति निषेधप्रवृत्तौ हि अनुबन्धकार्येपि अनल्विधौ इत्यस्य निषेधस्य यदि प्रवृत्तिः भवति स्म तथा चेत् त्वादेशस्य ल्यपः कित्वा प्रसक्तेः नाम त्वादेशः यः वर्तते ल्यपु त्वास्थाने विहितः यः आदेशः ल्यपु तस्य कित्वा प्रसक्तेः तस्मिन् परतः नाम तादृशे ल्यपि परतः ईत्वस्य अप्रसक्त्या नाम ईत्वं तत्र न प्रवर्तेत एव तन्निषेधवैयर्थ्यं स्पष्टमेव नाम न ल्यपि इति निषेधः तत्र व्यर्थः स्यात् व्यर्थः सञ्ज्ञापयति अनुबन्धकार्ये अनल्विधौ इति निषेधः न प्रवर्तते इति भावः तेन किमायातं तेन इदमायातं तदेव अतः वक्ष्यमाणा इत्यत्र स्थानिवत्वेन अत्रापि तथैव नाम ऋटि विद्यमानं ऋदित्वं टित्वं च वा स्थानिवद्भावेन शानचि प्रविशति इति कृत्वा तत्र उगितश्च इति वा टिड्ढाणयदोष इति वा इत्यनेन ङी प्राप्तः भवति तदेव कथनस्ति अतो वक्ष्यमाणा इत्यत्र स्थानिवत्वेन शानचष्टित्वात् नाम शानचः टित्वात् उगित्वाच्च ङीप् दुर्वारः इत्याशङ्क्य परिहरति तत्र ङी प्राप्तः एव भवति इति आशङ्कां पुरस्कृत्य परिहारं करोति किं परिहरति वक्ष्यमाणेत्यादिना मूले पश्यन्तु वक्ष्यमाणा इत्यत्र टित्वात् उगितत्वाच्च ङी प्राप्तः सम्यक् तदेव कथ्यते वक्ष्यमाणा इत्यत्र टित्वात् उगितत्वाच्च ङी प्राप्तो न भवति इत्यन्वयः न मूले उक्तं खलु प्राप्तः परन्तु न भवति न भवति इति अग्रिमपङ्क्तौ अस्ति अन्ते पश्यन्तु यासुटः ङित्वेन लकाराश्रयमनुबन्धकार्यं नादेशानामिति ज्ञापनान्न भवति इत्युच्यते ङी प्राप्तः परन्तु न भवति नाम प्राप्तः न भवति कथं न भवति तत्र तु महान् सिद्धान्तः अग्रे पठनीयः वर्तते एवं खलु परन्तु प्राप्तः अस्ति एतावता प्राप्तः अस्ति निवृत्तिः तु कथनीया वर्तते लक्ष्यं दीक्षितानुसारेण लक्ष्यं तु वक्ष्यमाणा इत्येव अस्ति नागेशेन खण्ड्यते सः वक्ष्यमाणी इति कथयति सः अग्रिमः विषयः व्याख्यायाम् ईषत् चर्चा करिष्यते परन्तु दीक्षितानुसारेण तु वक्ष्यमाणा इत्येव वर्तते सम्यक् ङी प्राप्तो न भवति व्याख्यातः कुत इत्यतः आहा कुतः तत्र प्रयोजनं कथयति यासुट इत्यादिना ज्ञापनादित्यन्तं मूले पङ्क्तिः पठ्यताम् अतीव मुख्या परिभाषा चापि अत्र अस्माभिः पठनीया अस्ति किं कथयति चेत् यासुटः ङित्वेन
लाश्रयम् अनुबन्धकार्यं नादेशानाम् इति ज्ञापनात् न भवति इत्युच्यते। तर्हि इदम् अवगन्तव्यं। लाश्रयम् अनुबन्धकार्यं नादेशानां, लाश्रयम् अनुबन्धकार्यं यद् भवति तत् आदेशानां न भवति इति वस्तुतः समाधानमस्ति। किं? लाश्रयम् अनुबन्धकार्यम् आदेशानां न भवति इति। लकाराश्रितं यद् अनुबन्धकार्यं वर्तते, लृट् इत्यत्र यद् अनुबन्धकार्यं वर्तते, लृट् टित्वात् तत्र एत्वादिकं भवति यत्, एवं खलु? तद् अनुबन्धकार्यम् आदेशानां न भवति। तर्हि टित्वं निमित्तीकृत्य यानि यानि कार्याणि भवन्ति तादृशं टित्तं निमित्तीकृत्य आदेशस्य नाम लाश्रयम् अनुबन्धकार्यं यद् वर्तते तद् अनुबन्धकार्यम् आदेशानां न भवति इति भावः इत्युच्यते। लकाराश्रित अनुबन्धकार्यम् आदेशानां न भवति इति समाधानं वर्तते। नाम यदि लकारः टित् वर्तते तर्हि तस्य टित्वं पुरस्कृत्य यत्किमपि कार्यं भवति तत् कार्यम् आदेशानां न प्राप्यमाणं भवति इति भावः। यथा लृट् इत्यत्र टकारः इति संज्ञकः वर्तते, ऋकारः अपि इति संज्ञकः वर्तते, अतः तस्य उगित्वं टित्वं च आदाय आदेशे किमपि कार्यं न भवति। आदेशे अपि टित्वं पुरस्कृत्य उगित्वं पुरस्कृत्य वा ङी प्रत्ययः न भवति इति भावः। टिदन्तत्वात् ङीपः प्रसक्तिर्न भवति इति भावः। परन्तु अस्मिन् समाधाने ज्ञापकं किं तद् खलु द्रष्टव्यं, तत्र अस्माभिः ज्ञातव्यं वर्तते। लाश्रयमनुबन्धकार्यम् आदेशानाम् इति या परिभाषा वर्तते सा यासुटः ङित्वेन ज्ञाप्यते। अयं च विचारः तिङन्ताधिकारे अपि आगमिष्यति। परन्तु तिङन्ताधिकारस्थं सूत्रं यासुटुपरस्मैपदेषु दात्वम् इच्छ इति यद्वर्तते तस्य सामान्येन अस्माकं परिचयः अपेक्षितः। यदि परिचयः नास्ति एकवारं सः तत्सूत्रं दृष्ट्वा आगन्तुं शक्यते, तस्य अर्थः सामान्यतया बुद्धौ स्थापयितुं शक्यते, ततः परम् अत्रत्यः विचारः पूर्णतया अवगतः भवति। प्रकृतेपि तस्य सूत्रार्थस्य अपेक्षितः अंशः अत्र उद्धरिष्यते। कथयति अग्रे पश्यामः। यासुटुपरस्मैपदेषु दात्तो ङिच्च इति लिङादेशानां तिप्तस्झि इत्यादि परस्मैपदानां लिङ् इत्यस्य ल यः वर्तते तस्य स्थाने तिप्तस्झि इत्यादयः ये विधीयन्ते तेषां परस्मैपदानामेव इत्युच्यते। यासुडागमस्य ङित्वं विहितं सूत्रकारेणैव विहितम्। एवं खलु? यथा तत्र भवेत् इति अस्ति, तत्र तिप् यः भवति प्रत्ययः तस्य यासुडागमः विहितः, तस्य यासुडः ङित्वमपि विहितम्। एवं खलु? तत्र ङित्वे तत्र ङित्वकरणस्य प्रयोजनानि भिन्नानि सन्ति। उदाहरणाय लिङ्लकारः एव वर्तते, भूयात्, गुणः न भवति। एवं खलु? गुणस्य अभावः भवति ङित्परत्वात्। अन्यानि अपि प्रयोजनानि भवितुमर्हन्ति, परन्तु पश्यन्तु अत्र कः विषयः। यासुडागमस्य ङित्वं विहितं, यदागमः इति न्यायेन यासुडागमः लिङादेशावयवः। परिभाषा का? यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते। आगमः
यस्य विहिताः वर्तन्ते तद्ग्रहणेन एव विहिताः वर्तन्ते, नाम तस्य अवयवाः एव भवन्ति, अवयवाः सन्तः एव तिष्ठन्ति, तेभ्यः भिन्नाः न भवन्ति। कथयति ततश्च स्थानिवत्वेन एव ङित्वस्य सिद्धेः, नाम लिङ्गः स्थाने विहितः कः? तिप् प्रत्ययः, तिप् तस्झि इत्यादयः विहितः, तिप् इति स्वीक्रियतामेकः। तर्हि स्थानिवद्भावेन यथा नलपि इति ज्ञापनात् उक्तं खलु, नाम अनुबन्धकार्ये अनल्विधौ इति निषेधः न प्रवर्तते, नाम स्थानिवद्भावः भवत्येव इति चेत् तत्र लिङ् यः वर्तते सः ङित् वर्तते, सः ङित् वर्तते। यदि सः ङिद्धर्मः स्थानिवद्भावेन तिपि अपि प्रविष्टः भवति। तिप् यदि ङित् वर्तते तर्हि तस्य आगमत्वेन यः आगतः यासुट्, यः तस्य अवयवभूतः वर्तते यास् इति, सः यास् अपि ङित्वं भजते यदागमन्यायेन, तदेव कथयन्नस्ति। ततश्च स्थानिवत्वेन एव ङित्वसिद्धेः यासुटः तद्विधिवैयर्थ्यं स्यात्। न ततः पूर्वं किमुक्तं, यदागमः इति न्यायेन सुडागमः लिङ्गादेशावयवः, यासुडागमः यः वर्तते सः लिङ्गादेशस्य अवयवभूतः वर्तते। अग्रे कथयति ततश्च स्थानिवत्वेन एव ङित्वसिद्धेः यासुटस्तद्विधिवैयर्थ्यं स्यात्। एवं नाम स्थानिवद्भावेन तिप् ङित् जायते, तिप् ङित् भवति यदि तर्हि तस्य अवयवः यः वर्तते सः अवयवः अपि ङित् भवति। यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति न्यायबलात्। तस्य च सरलार्थः मया उक्तः एव, नाम आगमः यस्य उक्तः वर्तन्ते तस्य एव अवयवभूताः भवन्ति। तर्हि इदानीम् अवयविनः ये गुणधर्माः ते अवयवस्यापि जायन्ते एव खलु। यदि अस्माकं समग्रम् आपादनखं शरीरम् अस्ति, हस्तमपि शरीरमेव वर्तते, नाम शरीरस्य एव अवयवभूतः वर्तते। अस्माकं यथा शरीरे अवयवानां शरीरे एव अन्तर्भावः, तद्वत् आगमानां ते आगमाः यस्य उक्ताः वर्तन्ते तेषामेव अवयवत्वेन तिष्ठन्ति, तेभ्यः पृथक् न भवन्ति। अतः तिप् अत्र ङित् वर्तते, अतः अयं यासुडपि ङिदेव वर्तते। तर्हि अस्य ङिद् विधानं पुनः सूत्रे यदुक्तं तद्व्यर्थं खलु। यासुड् परस्मैपदेषु दात्तः ङित् च इत्युच्यते तत्र। अतः तद् ङिद् विधानं व्यर्थमेव खलु, तदेव कथयति वैयर्थ्यं स्यात्, नाम तद्विधिवैयर्थ्यं स्यात्। कथयति अतः लाश्रयमनुबन्धकार्यमादेशानां न इति विज्ञायते इति। नाम लाश्रयं यद् अनुबन्धकार्यं भवति तत् आदेशानां न भवति इति भावः। लाश्रयम् अनुबन्धकार्यं किं ङित्वं वर्तते, तत् आदेशानां न भवति। नाम लिङ् इति ङित् वर्तते यदि, तर्हि लिङ्गादेशः यः वर्तते सः ङित् न भवति वा न वा इति अस्ति। त्वा ल्यप् अत्र तु लाश्रयः प्रसङ्गः नास्ति, न ल्यपि इत्यादौ तत्र तु लाश्रयः प्रसङ्गः नास्ति, तत्र लकारचर्चा नास्ति। तत्र तु अनल्विधः अपि स्थानिवद्भावः भवति, परन्तु तत्र अनल्विधः अपि स्थानिवद्भावः भवति इति नियमः अत्रापि नाम लादेशप्रसङ्गे अपि अनल्विधौ अपि स्थानिवद्भावस्य प्रसक्तिं करोति स्म, परन्तु अनिष्टता भविष्यति। तदेव उक्तम्। अतः लाश्रयमनुबन्धकार्यमादेशानां न इति विज्ञायते, नाम यासुटः ङित्करणम् एव लाश्रयमनुबन्धकार्यं नादेशानाम् इति ज्ञापयति। अन्यथा ङित्करणं व्यर्थं स्यात्, यासुटु परस्मैपदेषु दात्तं ङिच्च इत्यत्र। एवं खलु। ततः किमायातं, ततः यदायातं तद् अग्रिमे पाठे पठिष्यामः। अद्यतने पाठे यावान् विषयः पठितः तं विषयं बुद्धौ स्थापयिष्यामः। अत्रैव मङ्गलं कुर्मः।
आम् मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते एवञ्च स्त्रीप्रत्ययप्रकरणस्यास्य पञ्चदशः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।